सर्वेभ्यः श्रोतृभ्यः मम राधावल्लभस्य अभिवादनम्। भारतीय ज्ञानपरम्परायाम् अनुबन्धचतुष्टयम् इति विषयमधिकृत्य व्याख्यानद्वयं मया पूर्वं प्रस्तुतम्। तत्र मया किं नाम अनुबन्धचतुष्टयं, के तत्र अवयवाः भवन्ति, अधिकारिविषयसम्बन्धप्रयोजनानि इति चतुष्टयं भवति। एतेषाम् अधिकारिविषयसम्बन्धप्रयोजनानां स्वरूपं विचारितम्। एतेषां च का उपादेयता, किं प्रयोजनं, प्रत्येकं परम्परायां प्रत्येकं ग्रन्थे कथम् अनुबन्धचतुष्टयम् अवश्यं प्रतिपादनीयं। तत्र पूर्वपक्षिणां मतमपि विवेचितं। पूर्वपक्षं परिकल्प्य अनुबन्धचतुष्टयस्य आवश्यकता नास्ति इति यदि कथ्यते तर्हि तस्य निराकरणं विहितम्। अनुबन्धचतुष्टयस्य प्रतिपादनं द्विधा भवितुमर्हति। प्रतिपाद्यदृष्ट्या द्विधा पुनर्भवितुमर्हति, प्रतिपादनरीतिदृष्ट्या। प्रतिपाद्यदृष्ट्या तु सामान्यम् अनुबन्धचतुष्टयं, विशेषम् अनुबन्धचतुष्टयम् इति द्विधा प्रतिपादनं भवितुमर्हति। कस्यापि शास्त्रपरम्परायाः सामान्यतो अनुबन्धचतुष्टयं यः सर्वेषु प्रकरणेषु सर्वेषु ग्रन्थेषु तां शास्त्रपरम्पराम् आश्रित्य विरचितेषु विनियुज्येत तादृशम् अनुबन्धचतुष्टयं सामान्यं भवति। कस्यापि प्रकरणस्य, कस्यापि ग्रन्थस्य, कस्यापि व्याख्यानविशेषस्य विशिष्टं यदि अनुबन्धचतुष्टयं प्रतिपाद्यते तर्हि विशेषम् अनुबन्धचतुष्टयं, विशिष्टं वा अनुबन्धचतुष्टयं तद्भवति। रीतिदृष्ट्या, प्रतिपादनशैलीदृष्ट्या द्विधा अनुबन्धचतुष्टयं भवितुमर्हति। कंठतः साक्षात् अभिधया वा प्रतिपादनम् अथवा परोक्षतया प्रतिपादनं। तत्र सामान्यस्य अनुबन्धचतुष्टयस्य साक्षात् प्रतिपादनं यद्भवति तस्य उदाहरणं मया वेदान्तसारग्रन्थे सदानन्दयति विरचिते कथम् अनुबन्धचतुष्टयं प्रतिपादितम् इति विमर्शे प्रस्तुतम्। इदानीं विशिष्टम् अनुबन्धचतुष्टयं शास्त्रविशेषस्य भवितुमर्हति। साक्षात् तस्य प्रतिपादनं न क्रियते, परोक्षतया प्रतिपादनं क्रियते। परोक्षप्रियाः वै देवाः इति श्रुत्युक्तेः परोक्षतया यदुच्यते तर्हि तस्य हृदयङ्गमत्वं, तस्य चारुता वा समधिकतरं जायते। परोक्षतया यदि अनुबन्धचतुष्टयं प्रतिपाद्यते तर्हि तस्य ग्राह्यता, तस्य विमर्शयोग्यता समधिकतरं भवेत्। नाट्यशास्त्रे अनुबन्धचतुष्टयं साक्षात् नैव विचारितं। नाट्यशास्त्रं नाम भरतमुनिप्रणीतः ग्रन्थविशेषः। नाट्यशास्त्रं सामान्यतया यः विषयः, तं विषयमधिकृत्य शताधिकाः ग्रन्थाः संस्कृतभाषायां सन्ति। तेषां सर्वेषाम् अनुबन्धचतुष्टयं सामान्यतया यदि भवति तर्हि तत्तु सामान्यं भवति। और नाट्यशास्त्रे ग्रन्थविशेषे यदि अनुबन्धचतुष्टयं पृथक्तया प्रतिपादितं तर्हि विशिष्टम् अनुबन्धचतुष्टयं तस्य ग्रन्थस्य तद्भवति। तदपि साक्षात् नैव प्रतिपादितम्, अभिधया नैव प्रतिपादितम् इति परोक्षरीत्या प्रतिपादितम्। अतएव परोक्षरीत्या प्रतिपादितस्य विशिष्टस्य अनुबन्धचतुष्टयस्य उदाहरणं नाट्यशास्त्रे यथा विद्यते तथा अहं विवेचनम् इदानीं करोमि। नाट्यशास्त्रस्य भरतमुनिप्रणीतग्रन्थस्य प्रथमा कारिका वर्तते। तत्र 36 अध्यायाः सन्ति। 6,000 प्रायः कारिकाः सन्ति। प्रथमकारिकायां सामान्यतया मङ्गलाचरणं कृतम्। एवं भवति शास्त्रपरम्परायां ग्रन्थस्य मङ्गलाचरणे एव अनुबन्धाः प्रतिपाद्यन्ते। नियतिकृतनियमरहितां लाधैकमयीम् अनन्यपरतन्त्रां नवरसरुचिरां निर्मितिमा ददति भारती कवेर्जयति इति प्रथमाया कारिका काव्यप्रकाशे वर्तते। तत्र काव्यस्य स्वरूपं प्रतिपादितं, तत्र विषयः प्रतिपादितः, सम्बन्धोऽपि प्रतिपादितः, प्रयोजनमपि प्रतिपादितम्। एवं च
मंगलाचरणद्वारेणैव अनुबन्धचतुष्टयस्य संकेतः भवति, मनोहरतया संकेतो भवति, तेन विचारः समधिकतरं गहनतया कर्तुं शक्यते इति दिक् उद्घाटिता भवति नाट्यशास्त्रेऽपि भरतमुनिना। प्रथमकारिकायां मङ्गलं तु कृतं प्रणम्य शिरसा देवौ पितामह महेश्वरौ इति पूर्वार्धं वर्तते कारिकायाः। शीर्षा देवौ पितामह महेश्वरौ प्रणम्य द्वितीय पंक्तौ उक्तम्, उत्तरार्धे उक्तं नाट्यशास्त्रं प्रवक्ष्यामि। देवौ पितामह महेश्वरौ शीर्षा प्रणम्य अहं नाट्यशास्त्रं प्रवक्ष्यामि इति तत्र उक्तम्। अहं भरतमुनिः नाट्यशास्त्रस्य तत्र प्रवचनं करिष्यामि। कस्य नाट्यशास्त्रस्य? ब्रह्मणा यदुदाहृतं, ब्रह्मणा यद् निदर्शनीकृतं विरचितं वा, ब्रह्मणा मह्यं यत् प्रदत्तं प्रादायि तस्य व्याख्यानमहं करिष्यामि इति तत्र प्रतिज्ञावाक्यं प्रथमकारिकायां कृतं। मङ्गलमपि आचरितं पितामह महेश्वरौ देवौ शिरसा प्रणम्य इति उक्त्वा। तत्र पितामह महेश्वरौ स्मृतौ अभिनवगुप्तपादाचार्यः आमनन्ति यत् अनेन स्मृतिः व्यभिचारी भावः संकेत्यते। अत्र व्यभिचारी भावानां तद्वारेण रसानां स्थायी भावानां च प्रतिपादनं स्यात् इति विषयः अत्र सूचितः। पितामह महेश्वरयोः स्मरणेन स्मृति व्यभिचारी भाव संकेतेन च देवौ दीप्यमानौ पितामह महेश्वरौ प्रणम्य इति उक्तं। पितामहः ब्रह्मा यः नाट्यवेदकर्ता, तस्य नाट्यवेदः मया नाट्यशास्त्रद्वारेण अत्र व्याख्यायते इति भरतमुनिः अत्र कथयति। तेन विषयस्यापि उद्घाटनं भवति। कः विषयः? नाट्यशास्त्रं नाम विषयः। नाट्यशास्त्रम् इति उत्तरार्धे नामग्रहणपूर्वकम् अपि शास्त्रस्य ग्रन्थस्यापि वा कृतं। तेन नटानां समूहः नाट्यं व नटस्य कर्म नाट्यम् इति द्विधा व्युत्पत्तिर्भवति। तो नटानां समूहः यदि इति अर्थः गृह्यते तर्हि नटानां कृते यत् शास्त्रम् इति नाट्यशास्त्रम् इति नाट्यशास्त्रस्य व्युत्पत्त्या अर्थो लभ्यते। तेन यः ग्रन्थः यत् शास्त्रं वा नटानां कृते भवति तस्य अहं ग्रन्थस्य इदानीं प्रतिपादनं करोमि इति तत्र के अधिकारिणः इति अधिकारिणोऽपि विवेचनं जातं। नटानां कृते वस्तुतः उपदिश्यते त एव अधिकारिणः, ये नटाः सन्ति। शिरसा प्रणम्य इति सर्वप्रथमम् उक्तम्। सामान्यः प्रणामः नास्ति, शिरो नमयित्वा प्रणामः कृतः। तेन आंगिकः अभिनयः सूचितः, शिरोभेदः अपि सूचितः। 13 शिरोभेदाः आंगिकाभिनयाध्याये 8-9 विशिष्य आंगिकाभिनयः भरतमुनिना नाट्यशास्त्रे प्रत्यपादि। तत्र शिरसः भेदाः 13 भेदाः सूचिताः। तत्र मूर्ध्ना नमनं क्रियते, नतं शिरः, तस्यापि सूचना भवति। शिरसा प्रणम्य इत्यनेन सम्मानभावः श्रद्धाभावः सूच्यते। तेन पुनः भावध्वनि संकेतितो भवति। एवं च आंगिकस्य अभिनयस्य भावानां च संकेतः शिरसा प्रणम्य देवौ पितामह महेश्वरौ इति पदानां प्रयोगेण भवति। पितामह महेश्वरौ इत्यत्र छेकानुप्रासः मह इति वर्णयोः आवृत्तेः छेकानुप्रासः अत्र भवति। तेन अभिनवगुप्तपादाचार्याः कथयन्ति यत् अलङ्कारस्यापि प्रयोगः अत्र देवता प्रीत्यर्थं मुनिना कृतः। यतो हि अलङ्कारेण देवताः प्रसीदन्ति। तेन नाट्यस्यापि प्रयोजनं सूचितं भवति। यत् सर्वमपि नाट्यं देवता प्रीत्यर्थं भवति, मनुष्याणां रञ्जनाय केवलं न भवति, वस्तुतः देवता प्रीत्यर्थं भवति, देवाराधनाय भवति।
इति नाट्यस्य प्रयोजनमपि सूचितम्। एवम् अधिकारी सूचितः, विषयः सूचितः, प्रयोजनं सूचितम्। अनयोः तत्र विषयप्रतिपाद्ययोः प्रतिपाद्यप्रतिपादकभावः सम्बन्धः भवति, तदपि सूचितम् एव। यतो हि भरतमुनिः प्रवक्ता, नाट्यशास्त्रमहं प्रवक्ष्यामि इति प्रतिपाद्यस्यापि सूचना अत्र दत्ता। एवञ्च अहं भरतमुनिः शिरसा पितामह महेश्वरौ प्रणम्य ब्रह्मणा उदाहृतं नाट्यशास्त्रं प्रवक्ष्यामि इति यत् कारिकायाम् उक्तं, तेन नाट्यशास्त्रस्य अधिकारी, विषयः, सम्बन्धः, प्रयोजनं च इति सर्वमपि सूचितं, किन्तु परोक्षतया सूचितं। परोक्षकथनस्य इदं वैशिष्ट्यं भवति यत् समग्रेऽपि ग्रन्थे आद्यन्तं पिनद्धं वा अनुस्यूतं वा अनुबन्धचतुष्टयं भवितुं शक्यते। ग्रन्थकारः आद्यन्तम् अनुबन्धानां संकेतं सातत्येन करोति। अतएव पूर्वं यदुक्तं यद् अनुबन्धचतुष्टय समग्रेऽपि ग्रन्थे अनुस्यूतं भवति, सातत्यं तत्र भवति इति अनुबन्धचतुष्टयस्य लक्षणेऽपि पूर्वम् उक्तम्। अनुबध्नाति, निरन्तर्येण अनुबध्नाति शास्त्रं, शास्त्रविशेषं ग्रन्थविशेषं वा अनुबन्धो नाम सः भवति। अनुबन्धचतुष्टयं यदि सातत्येन अनुबध्नाति तर्हि समधिकतरं महनीयता तस्य भवति। महीयते अनुबन्धचतुष्टयम् एतेन। नाट्यशास्त्रे प्रथमाध्यायात् अन्तिमम् अध्यायं यावत् अनुबन्धचतुष्टयाः सातत्येन अनुवर्तन्ते इति विशेषः। अन्तिमे अध्याये नटानां प्रति मुनीनां शापः, तेषां निर्वासनम्, अनन्तरं च शापनिवृत्तिः इति आख्यानं प्रस्तुतं। तत्रापि नाट्यस्य प्रयोजनं, नाट्यस्य अधिकारिणां, विषयस्य पुनः सूचना दृढीकृत्य प्रदत्ता। अतः मुहुर्मुहुः अनुबन्धचतुष्टयं दृढीक्रियते, तेन तस्य आवश्यकता अपि समग्रे ग्रन्थे वस्तुतः वर्तते इति स्थापितं भवति। अतः समग्रेऽपि प्रथमेऽध्याये अनन्तरम् उत्तरवर्तीषु अध्यायेषु अपि अनुबन्धचतुष्टयस्य प्रतिपादनं भरतमुनिना सातत्येन विहितं। दिङ्मात्रम् उदाहरीते, प्रथमाध्यायतः एव उदाहरीते। यतो हि प्रथमकारिकायां धर्मवीरस्यापि संकेतः कृतः। यतो हि सकलहितकरण प्रवृत्त उत्साह संपदोपेतस्तदभिवृद्धये तत्प्रत्युहापसिसारैषया स्वविज्ञानक्रमोपारूढ़ गुरुरूप ब्रह्म सर्वाधिपति परमेश्वर विषयां स्मृत्योत्सुक्य धृति स्मृत्यादि विलक्षणां तदुचितांगिका वाचिक अनुभाव प्रकटन पूर्वं स्वप्रवृत्ति प्रयोजनमेव निरूपयति इति अभिनवगुप्तपादाचार्याणां गुरु भट्टतोतः समाम्नाति। अत्र उत्साह संपत् सूचिता, सोत्साहं प्रणमामि। अनेन प्रणामेन प्रत्युहानाम् अपसारणं भवतु। ब्रह्मणः स्मरणेन सर्वाधिपति परमेश्वर विषयां स्मृत्योत्सुक्य धृतिमत्यादि विलक्षणां प्रवृत्तिं स्वकीयां सूचयति। तेन धर्मवीरोऽपि अत्र सूच्यते। स्मृत्योत्सुक्य धृतिमत्यादयो व्यभिचारी भावाः अपि प्रतीयन्ते इति भट्टतोतस्य मतं वर्तते। एवं ब्रह्मणा प्रवर्तितत्वात् ब्रह्मा हि परमात्मा वर्तते। तस्य आराधनम् अत्र कृतं, तेन शान्तरसाक्षेपोऽपि भवति इत्यपि भट्टनायकस्य व्याख्यानम् अत्र वर्तते। अनन्तरं च नाट्यशास्त्रं यथा आरभ्यते तत्र कथं नाट्यं प्रवृत्तं, कथं नाट्यशास्त्रस्य रचना जाता इति प्रसङ्गविशेषेण भरतमुनिना प्रतिपादितं। पंचमुनयः
केचन मुनयः भरतमुनिम् उपगम्य नाट्यविषये पंच प्रश्नान् उपस्थापयाम बभूवुः। योऽयं भगवता सम्यग् ग्रथितो वेद संहितः नाट्यवेदः कथं ब्रह्मन् उत्पन्नः कस्य वा कृते कत्यङ्गः किं प्रमाणश्च प्रयोगश्चास्य कीदृशः सर्वमेतद् यथा तत्त्वं भगवन् वक्तुमर्हसि इति आत्रेय प्रभृतीनां मुनीनां प्रार्थना भरतमुनिं प्रति। नाट्यशास्त्रस्य प्रथमाध्याये प्रारब्धे प्रसंगे तत्र भवति तेन भरतमुनिः कथयति यत् अहं वः सर्वं कथयिष्यामि, कथं पंचप्रश्नानाम् उत्तरम् अहं दास्यामि। पंचप्रश्नाः के सन्ति? नाट्यवेदः कथम् उत्पन्नः इति प्रथमः प्रश्नः। कस्य वा कृते उत्पन्नः? कत्यङ्गः, कति अङ्गाः तस्य भवन्ति? किं प्रमाणः, कति प्रमाणानि तस्य भवन्ति? प्रयोगश्चास्य कीदृशः, कथम् एतस्य प्रयोगः भवति इति पञ्चप्रश्नाः अत्र उत्थापिताः। एतेन नाट्यस्य विषयः प्रयोगः कीदृशः भवति इति कथनेन सर्वमपि नाट्यप्रयोगः कथं भवति इति व्याख्याता विधिः व्याख्यातः भरतमुनिना। कस्य वा कृते इति अत्यन्तं रमणीयतया प्रतिपादितं। दुःखार्तानां शमार्तानां शोकार्तानां तपस्विनां विश्रामजननम् एतद् नाट्यमेतद् भविष्यति इति ब्रह्मणा उक्तं तत्र। तत्र सर्वेषां कल्याणाय एतद् नाट्यं भविष्यति। सार्ववर्णिकम् एतद् वर्तते, सार्ववर्णिकः पंचमो वेदः अयं वर्तते इत्यपि तत्र उक्तं। तो नाट्यस्य कथं नाट्यवेदस्य सृष्टिर्जाता यद् देवाः ब्रह्माण्डं गत्वा ऊचुः यद् इदानीं त्रेतायुगः समारब्धः, लोकाः सुखिताः दुःखिताः सन्ति, तेषां सर्वथा आनन्दमयं जीवनं न वर्तते। वेदात् सर्वेषां कृते, सर्वेषां वर्णानां कृते सुलभाः न सन्ति। शूद्रादीनां कृते वेदाः न सुलभाः सन्ति। अत एव पंचमस्य वेदस्य सृष्टिं भवता क्रियेत। भ्रमणापि चतुर्णां वेदानां स्मरणं कृत्वा ऋग्वेदात् पाठ्यं, सामवेदात् गीतिं, यजुर्वेदात् अभिनयम्, अथर्ववेदाच्च रसम् इति चत्वारि तत्त्वानि आदाय नाट्यवेदस्य सृष्टिः कृता। एतेन कति अङ्गः इति प्रश्नस्यापि समाधानं प्रथमे अध्याये कृतं। केषां कृते नाट्यं भवति? ब्रह्मा स्वयमेव विस्तरेण विवेचयति यद् अत्र कस्यापि कृते पक्षपातो न भवति, सर्वेषां कृते शुभाशुभविकल्पनम् एतद् नाट्यं भवति इति विस्तरेण प्रतिपादनं कृतं। कीदृशः प्रयोगः इति चतुर्थः यः प्रश्नः वर्तते, तस्य समग्रेपि नाट्यशास्त्रे तस्य उत्तरं भरतमुनिना संयोजितं। तेन नाट्यस्य सर्वेपि विषयाः के विषयाः अत्र प्रतिपाद्यन्ते इति गृहीतं भवति। एवञ्च नाट्यवेदः कथं ब्रह्मन् उत्पन्नः इति प्रथमः प्रश्नः, कस्य कृते उत्पन्नः इति द्वितीयः, कत्यङ्गः कानि कानि अङ्गानि तस्य भवन्ति इति पञ्चाङ्गं नाट्यम् अभिनयादिकानि पंच अङ्गानि तस्य भवन्ति इति समाधानम् एकं वर्तते। किं प्रमाणः, केन प्रमाणेन कीदृशम् अङ्गं ज्ञायते, अथवा लोको वेदस्तथाध्यात्मम् इति प्रमाणं त्रिविधं स्मृतम् इति प्रमाणमीमांसापि नाट्यस्य इतरशास्त्रेभ्यः पृथक् प्रत्यपादि कीदृशः प्रयोगः इति पंचमः प्रश्नः। चतुर्थः प्रश्नः नास्ति, पंचमः अयं वर्तते इति पंचानां प्रश्नानां समाधाने वस्तुतः भरतमुनिना सर्वस्य नाट्यशास्त्रस्य और नाट्य विषयस्यापि अनुबन्धचतुष्टयं प्रतिपादितं, किन्तु साक्षात् अभिधया नैव प्रतिपादितम्। अनन्तरं च अन्यत्रापि नाट्यशास्त्रे अथवा प्रथमे अध्याये वा अधिकारी विषय संबंध प्रयोजनानाम् एवमेव मुहुर्मुहुः क्रियते। तेन नाट्यशास्त्रस्य सर्वेपि विषयाः सुगमतया बोद्धुं शक्यन्ते। एवं अनुबन्धचतुष्टय विचारपुरस्सरं यदि विवेचनं भवति तर्हि शास्त्रस्य व्यवस्था समञ्जसा जायते।
इत्येतावदेव उक्त्वा अनुबन्धचतुष्टय विचारविमर्शमिदानीम् इदम् एतं वा संहरामि। सर्वेभ्यः धन्यवादाः। नमो नमः।